नमः सर्वेभ्यः। अद्य वयं पुनः अवशिष्टानि उदाहरणानि अव्ययभावस्य पठिष्यामः। स्लैड् शेर् करोमि। अणुविष्णु इति यावत् अस्माभिः अधीतं चेत् किं किं जातं तस्य एकवारं संक्षिप्तं स्मरणं कुर्मः। अव्ययं विभक्ति अर्थे अस्माभिः अव्ययं दृष्टम्। अधिहरि अधिविष्णु इत्यादिकं कर्तुं शक्यम्। अव्ययं विभक्ति समीपार्थे किम् अव्ययम् उपयुक्तम्? उदाहरणसहित किम्? अनु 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 न उप उप सॉरी उपकृष्णम् उपकृष्ण अव्ययं विभक्ति समीप समृद्धि इत्यस्य कृते समृद्धि इत्यस्य कृते आसीत् मद्राणां समृद्धिः सुमद्रम्। उदाहरणसहितम् अव्ययं स्मर्तव्यं, तेन अव्ययभावसमासः सम्यक् ज्ञास्यते। समृद्धि समृद्धेः अभावः वृद्धिः। उदाहरणं किं? यवनानां वृद्धिः दुर्यवनं दुर् इति उपयुज्यते। दुर्यवनं समृद्धि वृद्धि अर्थाभावः अस्य किम् उदाहरणम् अधीतम्? न लिखितानि उदाहरणानि वदन्तु। मोठं एकदम सूत्र आहे ते ना सगळं न अस्माभिः अव्ययं विभक्ति समीपे तेन सूत्रेण एव सर्वत्र कार्यं भवति, किन्तु प्रत्येकस्य कृते एकैकं पदं तत्र उपयुज्य, यथा विभक्ति इत्यस्य कृते अधि, समीपम् इत्यस्य कृते उप, तथा अर्थाभाव इत्यस्य कृते किं दृष्टं? प्रार्थना जी किमपि अति अति with absence, right? अति नाम absence और नाश। अत्र अर्थाभाव उदाहरणं किम् उक्तमासीत्? न स्मर्यते। अस्तु, अहं प्रदर्शयामि पुनः। एकैकं पश्यन्तः अग्रे गच्छामः। एतेषां पारायणं पुनः विधातव्यं, तेन मनसि सर्वदा भविष्यति। अर्थाभावः निर् इति अव्ययम् उपयुज्यते। अत्ययम् इत्यस्य कृते अति, नाश इत्यस्य कृते असम्प्रति नाम पुनः अति उभयत्र अपि, किन्तु अर्थमध्ये व्यत्यासः वर्तते। प्रादुर्भावः तथा अनु नवमम् उदाहरणम् अस्माभिः अधीतम्। अनुविष्णु अनुपदम् इति अधीतम्। अधुना एते अर्थाः निर का एग्जाम्पल क्या बताया? निर्मक्षिकम्, मक्षिकानाम् अभावः। निर्मक्षिकम्, एतत् सर्वम् अधुना नवमसूत्रपर्यन्तम् अस्माभिः अधीतम्। पश्चात् एतत् सर्वं जातम्। रथानां पश्चात् अनुरथं सर्वे सैनिकाः आगताः इति वक्तुं शक्यते। अनुरथं सर्वेपि सैनिकाः आगताः। अनुविष्णु गच्छामि। इतोपि सर्वत्र केन कस्यापि नाम स्वीकर्तव्यं, तत्र समासः कर्तव्यम्। अनुरामं गच्छन्ति अयोध्यावासिनः इत्यादिकं सर्वम्। अधुना अग्रिमम् अस्ति
योग्यता वीप्सा पदार्थानतिवृत्ति सादृश्यानि यथा अर्थाः। यथा इति शब्दस्य चत्वारः अर्थाः। यथा इत्यस्य योग्यता, योग्यम् उचितम् इत्यपि अर्थः भवति। तस्य कृते रूपं किं? रूपस्य योग्यम् अनुरूपम्। अत्रापि अनु इति उपसर्ग एव प्रयुज्यते। यथा अर्थे अणु इत्यस्य प्रयोगः। तथैव गुणस्य योग्यम् अनुगुणम्, अनुगुणम् इति उपयुज्यते। कुलस्य योग्यम् अनुकूलम् इति उपयुज्यते। रूपः, रूपस्य योग्यम् अनुरूपम्। यक्षानुरूपः बलिः इति प्रसिद्धम्। योग्यता नाम तस्य योग्यं यद्वर्तते तादृशः। कुलस्य योग्यः, गुणस्य योग्यः इति कर्तुं शक्यते। योग्यं योग्यम्। I have one question. So anurup we use it as compatible, right? मराठी, हाँ मराठी में तो वो अलग है क्या? ना वो भी मतलब उसका अर्थ जरा व्यत्यास है, उसका अर्थ का अलग अर्थ है। लेकिन यहाँ अनुरूप, अच्छा, रूप के योग्य जो है उसको अनुरूप बोल। उनको यदि विवाह अच्छा। प्रसंग है, यदि हाँ, ये वाला शब्द यूज कर किया जा सकता है। अच्छा। वीप्सा, वीप्सा इत्यस्य अर्थः भवति पुनः पुनः। पौनः पुन्येन या कापि क्रिया प्रदर्श्यते तत्र वीप्सार्थे पुनः किम् उपयुज्यते? प्रति इति अव्ययम् उपयुज्यते। अर्थम् अर्थं प्रति, प्रत्यर्थं, दिनं दिनं प्रति, प्रतिदिनं, एकम् एकं प्रति, प्रत्येकम्। अत्र यथा इति शब्दस्य एव सः अर्थः। किं? प्रत्येक इति, प्रत्येकम् इति। पदार्थानतिवृत्ति नाम अनुल्लङ्घ्य, अनुलङ्घ्य इति तत्र अर्थः कर्तव्यः। शक्ति अनुसारेण यत्किमपि कर्तव्यं। शक्तिम् अनतिक्रम्य, शक्तेः उल्लङ्घनं न कृत्वा तत्र उपयुज्यते। यथा शक्ति, यथाशक्ति। अत्र यथाशक्तिः इत्यादिकं न भविष्यति। कथं? यथा अस्माभिः अधिहरि अथवा अणुविष्णु इत्यादिकं साधितं खलु। तत्र सुबन्तप्रत्ययाणां लोपः सर्वत्र भवति। अकारान्तं शब्दं विहाय अकारान्ते केवलम् अम् इति आदेशः, पंचमे मध्ये भेदः, तृतीयसप्तम्योर् तत्र बहुलं विकल्पेन रूपद्वयं भवति। यथाशक्ति, यथामति, संस्कृतमध्ये एवं विसर्गरहितं रूपम् उपयुज्यते अव्ययत्वात्। यथा विधिहुताग्नीनां यथा कामार्चितार्थिनां, चितार्थिनाम् इति रघुवंशे अस्माभिः प्रथमे एव सर्गे अधीतं। यथा इति पदेन सह। यथा विधि नाम किं? विधिम् अनतिक्रम्य, उल्लङ्घनं, विधेः उल्लङ्घनं, शास्त्र विहित आदेशस्य उल्लङ्घनं न कृत्वा इति अर्थः। यथा काम नाम किं? यथा इच्छा, यथेच्छा इति वदामः खलु। मया अद्य यथेष्टभोजनं कृतं, तथैव अत्र यथेष्ट, यथा इष्टमासीत्, इष्टम् अनतिक्रम्य इति अर्थः। चतुर्थः अर्थः यथा इति शब्दस्य भवति सादृश्यं, समानता इत्यस्मिन् अर्थे भवति। हरेः सादृश्यं स हरिः, सः हरेः सादृश्यं वर्तते। अधुना एतद्रूपं कथं साधनीयं सर्वत्र भवन्तः जानन्ति एव। रूपस्य योग्यम् अनुरूपम् इति रूपं करणीयं। रूपस्य षष्ठी विभक्ति वर्तते, योग्यम् इति प्रथमान्तं। तत्र रूपं यदि अलौकिक विग्रह कर्तव्यश्चेत् किं तत्र पदम् आगमिष्यति? रूप षष्ठी विभक्तेः प्रत्ययङ्गस्, पुनः योग्यम् इत्यस्य कृते अधुना योग्यतार्थे तत्र अनु इति उपयुज्यते। रूपङ्गस् योग्यम् इत्यस्मिन् अर्थे अनु इति पदं वर्तते। तत्र किं कर्तव्यम्? अव्ययभाव समासकेन अव्ययं विभक्ति समीप समृद्धि इत्यनेन सूत्रेण भवति।
ततः प्रथमानिर्दिष्टम् उपसर्जनं पूर्वम् अनेन किं प्रथमानिर्दिष्टं समास उपसर्जनम् अनेन उपसर्जन संज्ञा उपसर्जनं पूर्वम् इत्यनेन पूर्वम् अनु रूप ङस् इत्यस्मिन् स्थितौ इत्यस्यां स्थितौ किं भवति संपूर्ण समुदायस्य प्रातिपदिक संज्ञा केन कृत समासाश्च अधुना प्रातिपदिक संज्ञा अस्ति प्रातिपदिकत्वात् किं करणीयं सुपो लुक् सुपः लुक् कर्तव्यः अवशिष्यते किम् अनुरूप इति अवशिष्यते ततः किम् अग्रे अव्ययीभावश्च सुप् तेन नपुंसकं तत्र अव्ययादासुप् अव्ययीभावश्च अनेन नपुंसकं स्यात् नपुंसकत्वात् तत्र स्वादि उत्पत्ति भवति वा स्वौजस्मौ सुप् अनेन सु इति उत्पत्ति सुप्रत्यय सु प्रत्ययस्य लोपः केन भवति अव्ययात् आप् सुप अनेन अव्ययादाप् सुपः इति सूत्रेण सुप् लुक् प्राप्नोति प्राप्ते सति नाव्ययीभावात् तत्र नाव्ययीभावात् तो पञ्चम्याः अनेन सूत्रेण किं करणीयं भवति अमादेशः सर्वत्र करणीयं ये सर्वदा स्मरन्तु यत्र कुत्रापि अकारान्त उदाहरणं लभते तत्र अव्ययात् आप्सुपः प्राप्नोति प्राप्ते सति अनेन सूत्रेण किं कर्तव्यं नाव्ययीभावात् अनेन सूत्रेण अमादेशः सर्वत्र कर्तव्यः तत्र रूपं साध्यते अनुरूपम् इति रूपं भवति तृतीया इत्यस्य कृते अपरं सूत्रम् अस्ति तृतीया सप्तम्योर्बहुलम् इति सर्वाण्यपि रूपाणि अस्माभिः लभ्यन्ते अत्र अनुकूलं तथैव प्रतिदिनमपि तथैव भवति प्रक्रिया समानामेव यथाशक्ति इत्यत्र नाव्ययीभावात् अतों तु पञ्चम्याः न प्रचलति कस्मात् तत् अदन्तपदं नास्ति अदन्त नाम अकारान्तं नास्ति तृतीया सप्तम्योर्बहुलम् अत्रापि न प्रवर्तते कस्मात् अदन्तत्व नास्ति अदन्तपदं नास्ति इति कृत्वा तत्र साक्षात् अव्ययात् आप्सुपः इत्यनेन विसर्गलोपः सुलोपः भवति इति कृत्वा यथाशक्ति यथामति यथाविधि इत्यादिकं भवति यथा कामं काम इति शब्दः अकारान्त तत्र अमादेशः भवति वा नाव्ययीभावात् अतों त्वपञ्चम्याः अनेन तत्सर्वं स्मर्तव्यम् अधुना सादृश्यं हरेः सादृश्यम् इत्यस्य कृते अग्रिमं सूत्रम् अधुना प्रचलति सूत्रम् एवं वर्तते अव्ययीभावे च काले अव्ययीभावे च अकाले कालवाचक शब्दः अग्रे न भवेत् इति तस्य अर्थः तदा किं भवति अव्ययीभावसमासे सः इति यः शब्दः वर्तते अथवा अव्ययं वर्तते तस्य अव्ययस्य स्थाने स इति आदेशरूपेण आगच्छति सहस्य स्थाने सः स्यात् अत्र स्मरन्तु सः इति साउण्ड् तु सेम् एव आगच्छति सः इति अव्ययस्य स्थाने स इति आदेशः भवति इति तस्य अर्थः उदाहरणं प्रतिपाद्यते हरेः सादृश्यं सहरि इति रूपं कथं भवति भवन्तः जानन्ति एव तत्र प्रक्रियां प्रदर्शयामि किञ्चित् हरेः सादृश्यम् अत्र किं भवति हरेः इति पदमस्ति सादृश्यम् इति सहरि हरि प्लस वस्तुतः तृतीयार्थे इदं भवति टा इति प्रत्ययः अस्ति हरि टा प्लस सः इति स्थिति सः इति अव्ययं केन सूत्रेण भवति अव्ययं विभक्ति समीप इत्यादिकं सर्वं भवति प्रथमानिर्दिष्टम् उपसर्जनं पूर्वं कृत्तद्धितसमासाश्च सुपो धातु प्रातिपदिकयोः एतत् सर्वं कृत्वा सहरि इति रूपं भवति प्रक्रियां पश्यन्तु एवं समानमेव यथाशक्ति इति रूपं यथा साधितम् अथवा अधिहरि इति रूपं यथा साधितं
अनुविष्णु इति पदं यथा साधितं प्रक्रिया सर्वा समाना एव। हाँ, I have a quick question. ये टा जो मिला ये कहाँ से मिला? वस्तुतः तत्र षष्ट्यर्थे कदा नाम तृतीयार्थे कदाचित् ङस् इति प्रत्ययस्य उपयोगः क्रियते। तत्र एका पङ्क्तिः अस्ति, अहम् अग्रिमायां कक्षायां पुनः अथवा कक्षायाः अनन्तरं ग्रुप् मध्ये स्थापयामि। नहीं वो माय क्वेश्चन इज कि ये विल वी हैव टू मेमोराइज दिस आल्सो, बिकॉज हमने जो अभी रटा है, रटा कहाँ है मतलब यूज कर रहे हैं हम मतलब मैंने कॉपी कर रखा है अपने उसमें, तो वो उसमें तो ये है नहीं, वी आर यूजिंग द स्टैंडर्ड वो राम वाला जो सु औजस वाला है, तो ये टा वो मुझे क्यूरियोसिटी है कि वो कहाँ फिट होगा इसमें, कैसे हमको मालूम चलेगा? हाँ, केवल इस उदाहरण में है वो टा प्रत्यय, अथवा उसके इसमें मत पढ़िएगा, आप डायरेक्टली षष्ठी का यूज करिएगा, हरि प्लस ङस् करिएगा। ओके, वस्तुतः क्या है, हरेः इति यद्यपि षष्ठी, किन्तु तत्र सः इति अव्ययं भवति खलु, सः इति अव्ययेन तत्र तृतीया कर्तव्या भवति, सः युक्ते अप्रधाने इति एकं सूत्रं वर्तते खलु, तेन तृतीया भवति कारकविभक्त्यर्थे। तृतीया अस्ति इति कृत्वा पुनः तृतीया विभक्तेः टा प्रत्ययः भवति, सु औजस् अम् औक्षस् टा, टाभ्याम् अनेन टा इति आगच्छति। ततः टा इति वस्तुतः ङस् भवेत् अथवा टा भवेत्, लोपः तु भवति एव। ओके, थैंक यू जी। गॉट इट। प्रक्रिया समानमेव, अव्ययं विभक्ति भाव, एतत् सूत्रम् एतत् सूत्रम् एतत् सूत्रम्, अन्य अन्ते किं भवति, सहरि। सहरि इत्यस्य अर्थः कः? सहरि अस्ति नाम सः हरेः सादृश्यं, तत्र कृष्णस्य सदृशः कश्चन आसीत् खलु, प्रद्युम्नः वा, प्रद्युम्नः सकृष्ण, तत्र सकृष्णं भविष्यति, अकारान्तत्वात् अम् आदेशः भविष्यति, सकृष्णम् आगच्छति नाम किं, प्रद्युम्नः आगच्छति इति अर्थः। कृष्णस्य सदृशः यः अस्ति सकृष्णम् इति। अग्रिमम् उदाहरणम् अधुना, योग्यता विप्सा इति, यथा इति शब्दस्य अर्थाः एते भवन्ति, योग्यता वीप्सा पदार्थानतिवृत्ति तथा सादृश्यम् इति, यथा इति शब्दस्य अर्थाः। ये 10वां जो वाला जो पॉइंट है, 10वां वाला उदाहरण जो है, उसमें 4 उदाहरण आपको मेमोराइज करने हैं। ओके, अभी 11वां उदाहरण हमें देखना है, आनुपूर्व्यम। आनुपूर्व्यम मतलब क्रम को फॉलो करते हुए, ज्येष्ठस्य आनुपूर्वेण नाम किम, तत्र ज्येष्ठता के क्रम के अनुसार, ज्येष्ठ उसके बाद कनिष्ठ कनिष्ठ कनिष्ठ, ऐसे जैसे कि हम बोलते हैं अनुज्येष्ठम तत्र प्रविशन्तु, मतलब क्या, पहले बड़े आएंगे, बड़े लोगों के बाद छोटे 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 ऐसे लोग प्रविष्ट होंगे क्रम से। अनुवृद्धम प्रविशन्तु नाम किम, प्रथमतः वृद्धाः ततः क्रमेण प्रविशन्तु इति अर्थः। यथा विद्यालय में हम पंक्तियां खड़ी करते थे, देखो बचपन में, तो वो पहले छोटा छोटा छोटा, बाद में जाकर के ऊंचा, तो वहाँ अलग क्रम होता था, वहाँ अनुकनिष्ठम इति भवति स्म, अत्र तु अनुज्येष्ठम इति। कथं साधनीयं, सरलम् एव, सर्वं सरलम्। अधुना भवन्तः सर्वं करिष्यन्ति। अनुज्येष्ठम् अव्ययं विभक्ति समीपानेन तत्र समासः विधीयते, प्रथमानिर्दिष्टम् उपसर्जनम् अनेन, तत्र प्रथमया निर्दिष्टम् अव्ययं यद् भवति तत्र उपसर्जनं संज्ञां प्राप्नोति। अत्र उपसर्जन संज्ञा कस्य, अनु इत्यस्य उपसर्जन कवत्, तस्य वर्णः तत्र उपस्थापयितुं शक्यते, अलग कलर में इसको रख सकते हैं, उसकी उपसर्जन संज्ञा हो गई। और उपसर्जन संज्ञा का फल क्या, उपसर्जनम पूर्वम, अत्र पूर्वम अनु इति पदं पूर्वम आगमिष्यति। तद्धित समासश्च संपूर्ण समुदायस्य तत्र प्रातिपदिक संज्ञा, प्रातिपदिक संज्ञायाः फलं किं, प्रातिपदिकस्य सुपः लुक् भवति इति अर्थः कर्तव्यः। प्रातिपदिकं यद् भवति तस्य सुपः, तस्मात् यः सुपः वर्तते तस्य सुपः लुक् कर्तव्यः, ङस् इत्यस्य लुक् कृतः। अवशिष्यते अनुज्येष्ठ।
अनुज्येष्ठ इत्यस्य अङ्गस् इत्यस्य लोपः अभूत् चेत् तस्य प्रातिपदिकसंज्ञा अस्ति वा? उच्यते आम्, प्रातिपदिकसंज्ञा तु अस्ति एव। कृत्तद्धितसमासाश्चाणेन कृता या प्रातिपदिकसंज्ञा, यद्यपि ङस् प्रत्ययस्य लोपः तथापि तस्य प्रातिपदिकसंज्ञा अस्ति एव। ततः किं भवति? अव्ययीभावश्च अनेन नपुंसकत्वं भवति। नपुंसकत्वात् तत्र स्वादि उत्पत्ति भवति बाय स्वौजस्मौट् इति एकं बृहत् सूत्रम् अस्ति, तेन सु इति आगच्छति। सु इति प्रत्ययस्य अधुना लोपः प्राप्ते सति लोपः प्राप्नोति केन? अव्ययात् आप्सुपः। अव्ययात् अव्ययीभावात् तत्र किं भवति? आप प्रत्ययस्य अथवा सुप्रत्ययस्य लोपः भवति, सु इत्यस्य लोपः प्राप्नोति। किन्तु अग्रिमं सूत्रम् आगच्छति नाव्ययीभावात् अतों त्वपञ्चम्याः। उच्यते अव्ययीभावात् अकारान्त यदि कश्चन अस्ति, समासान्ते यदि अकारान्तः शब्दः अस्ति चेत् ततः अम् आदेशः सर्वत्र भवति अपञ्चम्याः, पञ्चमीं विना इति अर्थः। सर्वत्र अमादेशः कर्तव्यः। अनुज्येष्ठम्, अत्र किञ्चित् पुनः टाइपो वर्तते। अनुज्येष्ठ अम् इति आदेशः कृतः, अनुज्येष्ठ अम्। ततः किम्? अमिपूर्वम् इत्यनेन सूत्रेण तत्र पूर्वरूपः भवति, अनुज्येष्ठम् इति वक्तव्यम्। एतदधुना साधितम्। अनुज्येष्ठम्, अनुज्येष्ठं प्रविशन्तु भवन्तः, भवन्तः सर्वेपि अनुज्येष्ठं प्रविशन्तु। नाम ज्येष्ठस्य पश्चात् अथवा ज्येष्ठस्य आनुपूर्वेण प्रविशन्तु इति अर्थः। अनुवृद्धं प्रविशन्तु इत्यादिकं सर्वं स्मरन्तु। यौगपद्य, यौगपद्य इत्यस्य अर्थः युगपत् इति शब्दं स्मरन्तु। युगपत् नाम साइमल्टेनियसली। अत्रापि टाइपो एव वर्तते, साइमल्टेनियसली युगपत् इति लिखामि। युगपत् साइमल्टेनियसली, अत्र किमपि परिवर्तनं नास्ति। हाँ, अत्र पुनः सः युगपत् इति किमपि दर्शयितुं सः इति अव्ययम् उपयुज्यते। सः इति अव्ययेन सह सर्वदा तृतीया कर्तव्या भवति। चक्रेण तृतीया प्रदर्शयितुं टा इति प्रत्ययः अस्ति। चक्र टा प्लस सः इति अव्ययम्। तस्य सः इत्यस्य किं भवति? अव्ययं विभक्ति तेन प्रथमया निर्दिष्टम् अव्ययं पदं किं चेत् सः इति अव्ययं पदं, तस्य उपसर्जन संज्ञा भवति बाय प्रथमा निर्दिष्टम् समास उपसर्जनं पूर्वम् इत्यनेन तस्य प्राक् प्रयोगः। सः प्लस चक्र प्लस टा इति स्थिति। अत्र किं वर्तते तत् अस्तु। अव्ययीभावे चाकाले इत्यनेन किम् उच्यते? प्रीवियस सूत्रम whatever we have studied, it says if there is a sah avyaya, on the place of that sah, sa adesha would come there. So rather than putting sah, we have to put sa. So sa plus chakra plus ta इति स्थिति वर्तते। संपूर्ण समुदायस्य तत्र प्रातिपदिक संज्ञा प्रातिपदिकत्वात् ततः टा इति प्रत्ययस्य लोपः अवशिष्यते। सचक्र, सचक्र इत्यस्मिन् पुनः नपुंसकत्वम् आयाति। नपुंसकत्वात् स्वौजस्मौच्छष्टाभ्याम् अनेन सूत्रेण स्वादि उत्पत्तिः भवति। तस्य सु इत्यादिकस्य किं भवति? पुनः लोपः भवति। अव्ययात् आप्सुपः इति प्राप्नोति, प्राप्ते सति लोपः प्राप्ते सति अग्रिमं सूत्रम् आगच्छति नाव्ययीभावात् अतों त्वपञ्चम्याः। पञ्चमीं विना सर्वत्रापि अम् आदेशः भवति। अम् आदेशः भवति। अधुना सचक्र अम् इति स्थितिः वर्तते। तत्र अमि पूर्वमनेन पूर्वरूपः सचक्रम् इति रूपं साध्यते। सचक्रं नाम किं? चक्रेण सहितम् इति। सचक्रम् इत्यादिकानि उदाहरणानि बहूनि लभन्ते। पश्यन्तु, अत्र पुनः टाइपो वर्तन्ते।
सचक्रम् इति विष्णुसहस्रनाम्नि कुत्रचित् लभते। सलक्ष्मणं गच्छति इत्यस्य कः अर्थः? लक्ष्मणेन सह गच्छति। तत्र यदि स्त्रीलिङ्गे किमपि शब्दः उपयुज्यते चेत् कथं भविष्यति? सपत्नी। सपत्नी गच्छति इति भवति। सपत्नी। साधु। अग्रिमम् यौगपद्य इति अभूत्। सादृश्यार्थे अधुना पुनः एकम् आगच्छति। प्रत्येकस्य उदाहरणम् अस्माभिः द्रष्टव्यं खलु। सादृश्यार्थे पुनः स इति अव्ययम् उपयुज्यते। सख्या सदृशः ससखी इत्यर्थः। तृतीया अस्ति सदृशार्थे सः इति अव्ययमस्ति। तृतीया भवति सखीटा सह प्रक्रिया समाना। सखीटा सह प्रथमा निर्दिष्टं सः इत्यस्य उपसर्जनसंज्ञा। उपसर्जनं पूर्वं सः इति पूर्वम् आगच्छति। सः इत्यस्य स्थाने अधुना वस्तुतः अत्र किं कर्तव्यम्? अतः एवं स्थापयामि। सः इति अव्ययस्य स्थाने स इति आदेशः भवति। सचक्र टा इति प्रत्ययस्य पुनः लोपः करणीयः बाय सुपो धातु प्रातिपदिक। क्रम तो एवमेव भवति। कृतद्धित समासर्षणेन सम्पूर्णस्य पदस्य प्रातिपदिक संज्ञा प्रातिपदिकत्वात् तत्र टा इति प्रत्ययस्य लोपः। ततः पुनः नपुंसकत्वं नपुंसकत्वात् स्वादि उत्पत्तिः। ततः अत्र अव्ययात् आप्सुपः प्राप्ते सति इति न वक्तव्यं, प्राप्तम् एव। सुपः लुक् भवति। सुपः लुक् क्रियते चेत् किम् अवशिष्यते? ससखी। एतद् उदाहरणम् अत्र नास्ति, अत्र भवेत्। न सादृश्यार्थः खलु। अत्र एव भवति, क्षम्यताम्। सप्रद्युम्न सकृष्णं नाम किं? कृष्णस्य कृष्णेन सह सदृशः इति भवति। प्रद्युम्नः कृष्णेन सह। एतदपि जातं। सम्पत्ति। सम्पत्ति इत्यस्मिन् अर्थे पुनः सः इति अव्ययस्य प्रयोगः। कथं साधनीयं? प्रक्रिया समाना। क्षत्राणाम् इति षष्ठी अस्ति इति कृत्वा ङस् ओस् आम् आम् इति बहुवचनान्त प्रत्ययः। क्षत्र आम् सः इति स्थिति। प्रथमा निर्दिष्टम् उपसर्जनम् अनेन उपसर्जन संज्ञा। उपसर्जनं पूर्वम् इत्यनेन सः इति पूर्वम् आगमिष्यति। सः क्षत्र आम्। ततः अव्ययीभावे चाकाले अनेन सूत्रेण सः इत्यस्य स्थाने स इति भवति चेत् स क्षत्र आम् इति स्थिति। प्रातिपदिक संज्ञा। सुपो धातु प्रातिपदिकयोः अनेन आम् इति प्रत्ययस्य लोपः। एकदेश विकृत न्यायेन प्रातिपदिक संज्ञा अस्ति एव। अव्यय किम् अभूत्? हँग झाला होता। प्रक्रिया समानमेव, एवमेव अवगच्छन्तु। सक्षत्रम् अत्र सम्पत्त्यर्थे अयं सः अव्ययम् उपयुक्तं। ततः साकल्य इति अर्थः। साकल्यार्थे पुनः स इति अव्ययं भवति। तृण टा सः प्रक्रिया समानामेव। सतृणम् अत्ति। अश्वः यदा अथवा अजा यदा चरणार्थं गच्छति सदा कियत् खादति सा उच्यते सतृणम् अत्ति। तृणमपि न परित्यजति, किमपि न परित्यजति इति अपि वक्तुं शक्यते। अथवा अस्य
उदाहरणं सतृणं सम्पूर्णार्थे उपयुज्यते। अस्य किमपि उदाहरणं यदि अन्यद् उदाहरणं लभते। तो संपूर्ण ये भी शब्द हो सकता है क्या? संपूर्णम न, यदि पूर्ण। संपूर्णार्थे एव सः इति अव्ययम् उपयुक्तं, संपूर्णं खादति। हाँ, okay. अच्छा, आप मतलब उदाहरण के तौर पे पूर्ण इति शब्द के साथ आप, हाँ, अच्छा, सम न, वहाँ तो सम इति उपसर्गः प्रयुक्त। उपसर्ग। okay. सोदनं खादति, सबोदनं खादति, ऐसा बन जाए ना। क्या क्या वाक्य बना सकते हैं? इसके कुछ एक्चुअली एग्जाम्पल्स हमें ढूंढने पड़ेंगे, लिटरेचर में से मिलेगा उसका। सतृणम, तृणमपि अपरित्यज्य संपूर्णं खादति इति तस्य अर्थः। एतदभूत् साकल्यार्थे। अन्त समाप्त्यर्थे अधुना नाम अग्निग्रन्थपर्यन्तम् अदति परिसीमा सीमां दर्शयितुम् अत्र पुनः स इति अव्ययम् उपयुज्यते। सः कियत् अधीते उच्यते, सः साग्नि अधीते। अग्निग्रन्थपर्यन्तम्, अग्निग्रन्थ इति अन्तिमः ग्रन्थः उच्यते। प्रक्रिया जानन्ति एव भवन्तः। सकारकम् अधीते अस्माभिः एवम् उपयोक्तुं शक्यते। अस्माभिः सकारकम् अधीतं नाम किं? कारकप्रकरणपर्यन्तम् अस्माभिः अधीतं। सतद्धितम् अधीतं नाम किं? तद्धितप्रकरणपर्यन्तम्। इतोपि किं किम् अधीतं? स महाभाष्यम् अधीतं, महाभाष्यमपि अस्माभिः अधीतम् इति अर्थः। अधुना प्रथमं सूत्रं वस्तुतः अद्य समाप्तम्। समयः कियत् अवशिष्टः न जाने। अधुना पारायणम् एकवारं कर्तव्यं। तत्र किं किं त्यक्तं, किं किं जातं तद् भवन्तः स्मरिष्यन्ति। मेरा एक क्वेश्चन है। जी बोलिए। ये जो सतृणम वाला एग्जाम्पल है, इसमें वो हम सह यूज कर रहे हैं, राइट? और वहां पे हम इंडिकेट ये करना चाह रहे हैं कि वो संपूर्ण खाता है, मीनिंग ही इज नॉट, ही और शी दे आर नॉट लीविंग एनीथिंग। यही तो कहना चाह रहे हैं हम, है ना? तो अगर हमको, अभी आई अंडरस्टैंड द एग्जाम्पल, लेकिन अगर हमको सह के साथ, बिकॉज सह इज ऑल्सो यूज्ड विद, सो फॉर एग्जाम्पल इफ आई डोंट वांट टू